गजाननं भूतगणादिसेवितं कपित्वजम्बूफलचारुभक्षम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। देव्याः श्री अर्गलास्तोत्रम्। ओम अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुः ऋषिः अनुष्टुप् छन्दः श्री महालक्ष्मी देवता श्री जगदम्बा प्रीतये सप्तशती पाठंगत्वेन जपे विनियोगः। ओम नमः चंडिकायै। मार्कंडेय उवाच। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुंडे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभविद्रावी विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तबीजवदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। शुम्भस्तैव निशुम्भस्य धूम्राक्षस्य चमर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। अचिन्त्य-रूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। नथेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुवद्भक्तिपूर्वत्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं ये त्वामर्चयन्ति भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि। देहि सौभाग्य आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि द्विषतां नाशं विदेहि बलमुच्चकै रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि देहि कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुरासुरशिरोरत्ना निष्कृष्टा चरणम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचंड दैत्यदर्पज्ञे चंडिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्ता संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी शतशतभक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि। हिमाचलसुतानाथा संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि।
इंद्राणीपति सद्भावा पूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचंडोत्तंडा दैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोद्धाना दत्तानंदा दयाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारा सागरस्याकुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशतीसंख्या परमो प्रोति संपदाम् ॐ इति देव्यार्गलास्तोत्रं श्रीदुर्गार्पणमस्तु। देव्याकीलकम् ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमा सरस्वती देवता श्रीजगदम्बा प्रीतये सप्तशती पाठङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकाय। मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीया मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्धन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायस्तु तच्च गुप्तं चकारः समापत्ति सन्पुण्यस्य त्वां यदा वह्नियन्त्रणा सोऽपि क्षेमवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्या अष्टमाम्यां वा समाहिता ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण खीलेन महादेवेन खीलितं यो निष्खीलां विदायैनां नित्यं जपति संस्तुतं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैपपठ्यतस्य भयं क्वापीह जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञाता प्रारब्धकुर्वीता न कुर्वाणा विनश्यति ततो ज्ञातैव सम्पन्नामिदं प्रारभ्यते बुधै सौभाग्यादिच यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यामिदं शुभं शनैस्तु जप्यमानेस्तु स्तोत्रसम्पत्तिरुच्यकै भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तूयते सा न किं जनयोः इति देव्याकीलकं सम्पूर्णं श्रीदुर्गार्पणमस्तु। तंत्रोक्तं रात्रिसूक्तम् ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसप्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वदा त्वं हि वषट्कारा स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिया मात्रात्मिका स्थिता
अर्धमात्रा स्थिता नित्यायानुश्चार्यविशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तदा संहृतिरूपान्ते जगतोऽस्य जगन्मयी महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महाश्री प्रकृतिस्त्वं च सर्वस्व गुणत्रयविभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्रीं त्वमीश्वरी त्वं ह्रीं त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तदा तुष्टि त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तदा शङ्किनी चापिनी बाणा भुशुण्डी परिगायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्त अतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिदस्तु सदसदखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयते महा यया त्वया जगत्स्रष्टा जगत्योत्पत्तियो जगत् सोऽपि निद्रावशं नीता कस्त्वां स्तोतुमीश्वरः विष्णुशरीरग्रहणा मम ईशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् स्वात्वमित्थं प्रभावै स्वैरुदा देवी संस्तुता मोहयैतौ दुरावर्षौ वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयता अच्युतो लघुः बोधस्य क्रियतामस्य हन्तुमेतौ महासुरौ इति तन्त्रोक्तं रात्रिसूक्तं सम्पूर्णम् श्रीदुर्गार्पणमस्तु।